यस्य च प्रयतो भूत्वायुर्याराज्यमन्वहम् श्रियः पञ्चदशश्च श्रियासततञ्जरेत् आनन्दः कर्दमश्चैव चित्तैर्विश्रुताः ऋषयस्ते त्रयः पुत्राः स्वयं श्रीदेवी देवता पद्मासने पद्मपूरो पद्माक्षे पद्मसम्भवे ममां भजस्व पद्माक्षे येन सौख्यं लभाम्यहम् अश्वदायी जगोदायी धनदायी महाधने धनं मे जुषतां देवी सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यम् अस्यष्टाय विगोरथम् प्रजानाम् हवसि माता आयुष्मन्तम् करोतु माम् चन्द्राभाम् लक्ष्मीमीशानाम् सूर्याभाम् श्रियमेश्वरीम् चन्द्रसूर्याग्निसर्वाभाम् श्रीमहालक्ष्मीमुपा